జై శ్రీరామ్మండి ఇప్పుడు మనం భగవద్గీత ఐదవ అధ్యాయం కర్మ సన్యాస యోగంలోని ఇరవై ఐదవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండు సార్లు చెప్తానండి మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి బ్రహ్మ నిర్వాణం ब्रह्मनिर्वाणम् ऋषयः ऋषयः क्षीणकल्मषाः क्षीणकल्मषाः छिन्नद्वैधा छिन्नद्वैधा यतात्मानः यतात्मानः सर्वभूत ితేర హితేర ఇప్పుడు మళ్ళీ లభంతే లభంతే బ్రహ్మ నిర్వాణం బ్రహ్మ నిర్వాణం బ్రహ్మనిర్వాణం రషయయ షయయీకల్ क्षीणकल्मषाः छिन्नद्वैधा छिन्नद्वैधा यतात्मानः यतात्मानः सर्वभूत सर्वभूत हिते हितेरताः ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి లభంతే బ్రహ్మ నిర్వాణం లభంతే బ్రహ్మ ఋషయ రషయ కల్మషా छिन्नद्वैधायतात्मानः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् लभन्ते ब्रह्म निर्वाणम् ऋषयः चीणकल्मषाः ऋषयश्चीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసార్లు చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి లభంతే బ్రహ్మ నిర్వాణం ఋషయక్షీణ కల్షా చిన్నైధాయతాత్మాన सर्वभूतहितेरताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः चिन्नद्वैधायतात्मानः तेरताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहितेरताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः चिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः चिन्नद्वैधायतात्मानः हितेरताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्म ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहितेरताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूत लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः चिन्नद्वैधायतात्मानः सर्वभूतहितेरताः रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः चिन्नद्वैधायतात्मानः हितेरताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहितेरताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहितेरताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहितेरताः लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूत हिते रताः लभन्ते ब्रह्म निर्वाणमुषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्म निर्वाणमु ऋषयः क्षीणकल्मषाः ఇప్పటి వరకు మనం భగవద్గీత ఐదవ అధ్యాయం కర్మ యోగంలోని ఇరవై ఐదవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి ఇరవై ఆరవ శ్లోకంతో మళ్ళీ కలుద్దాం జై శ్రీరామ్ రామ రామ Krishna Hare Hare